अथ दशमोऽध्यायः। श्रीभगवानुवाच। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। अथ दशमः अध्यायः। विभूतियोगः। श्री भगवान् उवाच। भूयः एव महाबाहो शृणु मे परमं वचः। यत् ते अहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता दशमोऽध्यायः। दशमोऽध्यायः। विभूतियोगः। विभूतियोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। भूय एव महाबाहो। भूय एव महाबाहो। शृणु मे परमं वचः। शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय। यत्तेऽहं प्रीयमाणाय। वक्ष्यामि हितकाम्यया। वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया।